नियोगः अस्य श्रीयादित्य कवचस्तोत्रमहामन्त्रस्य अगस्त्यो भवान् ऋषि अनुष्टुप्छन्दादित्यो देवता श्रीबीजम् निं शक्तिसुकीर्णकम् ममादित्यप्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानम् जपाकुसुमसङ्काशम् द्विभुजं पद्महस्तकं सिन्दूरम्बरमाल्यम् च रक्तगन्धानुलेपनम् माणिक्यरत्नखचित सर्वाभरणभूषितम् सप्ताश्वरथवाहम् तुमेरु चैव प्रदक्षिणम् देवासुरवरैर्वन्द्यम् वृणिभिः परिसेवितम् ध्यायेत् पठेत् सुवर्णाभम् सूर्यस्य कवचम् मुदा अथ कवचम् घृणिपातु शिरोदेशे सूर्यभातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणम् पातु सदा भानु मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्र कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः करवब्जकर पातु हृदयं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनिः ऊरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्फौ पातु त्विषां पतिः पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः आदित्यकवचं पुण्यमभेद्यम् वज्रसन्निभम् सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थम् ध्यायेदादित्यमण्डलम् आदित्यमण्डलस्तुतिः अनेकरत्नसंयुक्तम् स्वर्णमाणिक्यभूषणम् कल्पवृक्षसमाकीर्णम् कदम्बकुसुमप्रियम् सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यम् पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायण शङ्कराय संरक्तचूर्णं स सुवर्णतोयम् स कुङ्कुमाभम् स कुशम् स पुष्पम् प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद घृणिपातु शिरोदेशे सूर्यभातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानु मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्र कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः करवब्जकर पातु हृदयं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनिः ऊरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्फौ पातु त्विषां पतिः पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः आदित्यकवचं पुण्यमभेद्यम् वज्रसन्निभम् सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थम् ध्यायेदादित्यमण्डलम् आदित्यमण्डलस्तुतिः अनेकरत्नसंयुक्तम् स्वर्णमाणिक्यभूषणम् कल्पवृक्षसमाकीर्णम्
कदम्बकुसुमप्रियम् सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यम् पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायण शङ्कराय संरक्तचूर्णं ससुवर्णतोयम् सकुङ्कुमाभं सकुशं सपुष्पम् प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। घृणिपातु शिरोदेशे सूर्यभातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानु मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्र कण्ठं पातु विभावसुः स्कन्धौ ग्रहपति पातु भुजौ पातु प्रभाकरः करवब्जकर पातु हृदयं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनिः ऊरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्फौ पातु त्विषां पतिः पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः आदित्यकवचं पुण्यमभेद्यम् वज्रसन्निभम् सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थम् ध्यायेदादित्यमण्डलम् आदित्यमण्डलस्तुतिः अनेकरत्नसंयुक्तम् स्वर्णमाणिक्यभूषणम् कल्पवृक्षसमाकीर्णम् कदम्बकुसुमप्रियम् सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यम् पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायण शङ्कराय संरक्तचूर्णं ससुवर्णतोयम् सकुङ्कुमाभं सकुशं सपुष्पम् प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। घृणिपातु शिरोदेशे सूर्यभातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानु मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्र कण्ठं पातु विभावसुः स्कन्धौ ग्रहपति पातु भुजौ पातु प्रभाकरः करवब्जकर पातु हृदयं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनिः ऊरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्फौ पातु त्विषां पतिः पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः आदित्यकवचं पुण्यमभेद्यम् वज्रसन्निभम् सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थम् ध्यायेदादित्यमण्डलम् आदित्यमण्डलस्तुतिः अनेकरत्नसंयुक्तम् स्वर्णमाणिक्यभूषणम् कल्पवृक्षसमाकीर्णम् कदम्बकुसुमप्रियम् सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यम् पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायण शङ्कराय संरक्तचूर्णं ससुवर्णतोयम् सकुङ्कुमाभं सकुशं सपुष्पम् प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। घृणिपातु शिरोदेशे सूर्यभातु ललाटकम् आदित्यो लोचने पातु
श्रुति पातु दिवाकरः घ्राणं पातु सदा भानु मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्र कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः करवब्जकर पातु हृदयं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनिः ऊरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्फौ पातु त्विषाम्पतिः पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः आदित्यकवचं पुण्यमभेद्यम् वज्रसन्निभम् सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थम् ध्यायेदादित्यमण्डलम् आदित्यमण्डलस्तुतिः अनेकरत्नसंयुक्तम् स्वर्णमाणिक्यभूषणम् कल्पवृक्षसमाकीर्णम् कदम्बकुसुमप्रियम् सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यम् पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायण शङ्कराय संरक्तचूर्णं ससुवर्णतोयम् सकुङ्कुमाभं सकुशं सपुष्पम् प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद घृणिपातु शिरोदेशे सूर्यभातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानु मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्र कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः करवब्जकर पातु हृदयं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनिः ऊरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्फौ पातु त्विषाम्पतिः पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः आदित्यकवचं पुण्यमभेद्यम् वज्रसन्निभम् सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थम् ध्यायेदादित्यमण्डलम् आदित्यमण्डलस्तुतिः अनेकरत्नसंयुक्तम् स्वर्णमाणिक्यभूषणम् कल्पवृक्षसमाकीर्णम् कदम्बकुसुमप्रियम् सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यम् पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायण शङ्कराय संरक्तचूर्णं ससुवर्णतोयम् सकुङ्कुमाभं सकुशं सपुष्पम् प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद घृणिपातु शिरोदेशे सूर्यभातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानु मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्र कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः करवब्जकर पातु हृदयं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनिः ऊरु पातु सुरश्रेष्ठो
जानुनी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्फौ पातु त्विषां पतिः पादौ दिनमणिः पातु मित्रोऽखिलं वपुः आदित्यकवचं पुण्यमभेद्यम् वज्रसन्निभम् सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थम् ध्यायेदादित्यमण्डलम् आदित्यमण्डलस्तुतिः अनेकरत्नसंयुक्तम् स्वर्णमाणिक्यभूषणम् कल्पवृक्षसमाकीर्णम् कदम्बकुसुमप्रियम् सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यम् पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायण शङ्कराय संरक्तचूर्णं ससुवर्णतोयम् सकुङ्कुमाभं सकुशं सपुष्पम् प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद घृणिपातु शिरोदेशे सूर्यभातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानु मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्र कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः करवब्जकर पातु हृदयं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनिः ऊरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्फौ पातु त्विषां पतिः पादौ दिनमणिः पातु मित्रोऽखिलं वपुः आदित्यकवचं पुण्यमभेद्यम् वज्रसन्निभम् सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थम् ध्यायेदादित्यमण्डलम् आदित्यमण्डलस्तुतिः अनेकरत्नसंयुक्तम् स्वर्णमाणिक्यभूषणम् कल्पवृक्षसमाकीर्णम् कदम्बकुसुमप्रियम् सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यम् पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायण शङ्कराय संरक्तचूर्णं ससुवर्णतोयम् सकुङ्कुमाभं सकुशं सपुष्पम् प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद घृणिपातु शिरोदेशे सूर्यभातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानु मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्र कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः करवब्जकर पातु हृदयं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनिः ऊरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्फौ पातु त्विषां पतिः पादौ दिनमणिः पातु मित्रोऽखिलं वपुः आदित्यकवचं पुण्यमभेद्यम् वज्रसन्निभम् सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थम् ध्यायेदादित्यमण्डलम्
आदित्यमण्डलस्तुतिः अनेकरत्नसंयुक्तम् स्वर्णमाणिक्यभूषणम् कल्पवृक्षसमाकीर्णम् कदम्बकुसुमप्रियम् सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यम् पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायण शङ्कराय संरक्तचूर्णम् स सुवर्णतोयम् स कुङ्कुमाभम् स कुशम् स पुष्पम् प्रदत्तमादाय च हेमपात्रे प्रशस्तनादम् भगवन् प्रसीद घृणिपातु शिरोदेशे सूर्यभातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणम् पातु सदा भानु मुखम् पातु सदा रविः जिह्वाम् पातु जगन्नेत्र कण्ठम् पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः करवब्जकर पातु हृदयम् पातु नभोमणिः द्वादशात्मा कटिम् पातु सविता पातु शक्तिनिः ऊरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्फौ पातु त्विषाम् पतिः पादौ दिनमणिः पातु पातु मित्रोऽखिलम् वपुः आदित्यकवचम् पुण्यमभेद्यम् वज्रसन्निभम् सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थम् ध्यायेदादित्यमण्डलम् आदित्यमण्डलस्तुतिः अनेकरत्नसंयुक्तम् स्वर्णमाणिक्यभूषणम् कल्पवृक्षसमाकीर्णम् कदम्बकुसुमप्रियम् सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यम् पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायण शङ्कराय संरक्तचूर्णम् स सुवर्णतोयम् स कुङ्कुमाभम् स कुशम् स पुष्पम् प्रदत्तमादाय च हेमपात्रे प्रशस्तनादम् भगवन् प्रसीद घृणिपातु शिरोदेशे सूर्यभातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणम् पातु सदा भानु मुखम् पातु सदा रविः जिह्वाम् पातु जगन्नेत्र कण्ठम् पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः करवब्जकर पातु हृदयम् पातु नभोमणिः द्वादशात्मा कटिम् पातु सविता पातु शक्तिनिः ऊरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्फौ पातु त्विषाम् पतिः पादौ दिनमणिः पातु पातु मित्रोऽखिलम् वपुः आदित्यकवचम् पुण्यमभेद्यम् वज्रसन्निभम् सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थम् ध्यायेदादित्यमण्डलम् आदित्यमण्डलस्तुतिः अनेकरत्नसंयुक्तम् स्वर्णमाणिक्यभूषणम् कल्पवृक्षसमाकीर्णम् कदम्बकुसुमप्रियम् सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यम् पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायण शङ्कराय संरक्तचूर्णम् स सुवर्णतोयम् स कुङ्कुमाभम् स कुशम् स पुष्पम् प्रदत्तमादाय च हेमपात्रे
प्रशस्तनादं भगवन् प्रसीद घृणिपातु शिरोदेशे सूर्यभातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानु मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्र कण्ठं पातु विभावसुः स्कन्धौ बृहस्पतिः पातु भुजौ पातु प्रभाकरः करवब्जकर पातु हृदयं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनिः ऊरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्फौ पातु त्विषाम्पतिः पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः आदित्यकवचं पुण्यमभेद्यम् वज्रसन्निभम् सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थम् ध्यायेदादित्यमण्डलम् आदित्यमण्डलस्तुतिः अनेकरत्नसंयुक्तम् स्वर्णमाणिक्यभूषणम् कल्पवृक्षसमाकीर्णम् कदम्बकुसुमप्रियम् सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यम् पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायण शङ्कराय संरक्तचूर्णं ससुवर्णतोयम् सकुङ्कुमाभं सकुशं सपुष्पम् प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद इति श्री आदित्यकवचम्।